नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं गद्यकाव्यस्य षष्ठभागस्य विषये आलोचनां कुर्मः। षष्ठभागस्य विषयस्य नाम भवति दशकुमारचरितं दण्डी। तर्हि आयान्तु विषयारम्भं कुर्मः। लोचनकाराभिनवगुप्तं दण्डी काव्यादर्शग्रन्थे स्मरति। दण्डिनः सप्तकृतयः सन्ति। ताश्च सप्तकृतयः इत्थं भवन्ति। नंबर 1 दशकुमारचरितं गद्यकाव्यं कथा। नंबर 2 काव्यादर्शः लक्षणग्रन्थः। नंबर 3 अवंतिसुंदरी कथा गद्यकाव्यं कथा। नंबर 4 छन्दोविच्छित्तिः। नंबर 5 कलापरिच्छदः। नंबर 6 द्विसन्धानकाव्यं। नंबर 7 वातमन्दिरम्। दण्डिनः सप्तग्रन्थेषु त्रयः ग्रन्थाः प्रसिद्धाः सन्ति। ते च ग्रन्थाः इत्थं भवन्ति यथा। नंबर 1 दशकुमारचरितं। नंबर 2 काव्यादर्शः। नंबर 3 अवंतिसुंदरी कथा। दशकुमारचरिते दण्डी यथा भौगोलिकवर्णनां करोति, तस्याः भौगोलिकवर्णनायाः ज्ञायते यत् अयं दण्डीः प्रभाकरवर्धनसमकालिकः आसीत्। यदि प्रभाकरवर्धनसमकालिकः दण्डी भवति तर्हि बाणभट्टात् पूर्ववर्ती स्यात्। अतः उच्यते इति साक्षात्कृते देवे राज्ञो यत् राज्यवर्धनः प्रीतिप्रकाशनं तच्च प्रेय इत्येव गम्यताम्। यदि राज्यवर्धनस्य कालः 747 तः 782 विक्रमाब्दः आसीत् तर्हि दण्डिनः कालः 737 तः 800 विक्रमाब्दः इति मन्यते। अवंतिसुंदरी कथा गद्यकाव्यानुसारं दण्डी दामोदरस्य प्रपौत्रः आसीत्। दामोदरस्य चतुर्षु पुत्रेषु कनिष्ठपुत्रः वीरदत्तः आसीत्। वीरदत्तस्य सूतः दण्डी भवति। दण्डिनः पितुः नाम वीरदत्तः भवति।
दण्डिनः मातुः नाम गौरी अस्ति। दामोदरः यः भवति तं च दामोदरं केचिद् भारवी अन्ये केचिद् भारवेः सुहृत् इति आमनन्ति। दामोदरः विष्णुवर्धनस्य अथवा सिंहविष्णोः काञ्चीनरेशस्य सभापण्डितः अभवत्। दामोदरस्य पुत्रः वीरदत्तः सिंहविष्णुसूतस्य महेन्द्रवर्मणः राज्ञः सभापण्डितः आसीत्। यदि दामोदरस्य पुत्रः वीरदत्तः सिंहविष्णुसूतस्य सभापण्डितः आसीत् तर्हि तस्य दामोदरस्य यः राजा आसीत् इत्युक्ते स च दामोदरः कस्य राज्ञः राजसभायां सभापण्डितः आसीत् इत्युक्ते राजवर्मणः सभापण्डितः आसीत्। अतः उच्यते दण्डी महेन्द्रवर्मणः सूतस्य नरसिंहवर्मणः सूतस्य राजवर्मणः सभाध्यक्षः अयं दण्डी आसीत् इति। नरसिंहवर्मणः स्थितिकालः 747 तः 782 विक्रमाब्दः भवति। अतः उच्यते अवन्तिसुन्दरी कथायां यथा भिन्नतीक्ष्णमुखेनापि चित्रं बाणेन निर्व्यथः व्याहारेषु जहौ लीलां न मयूराः। बाणमयूरयोः कवयोः वर्णनात् ज्ञायते यत् दण्डी बाणमयूराभ्यां परमेवासीत्। नाम दण्डिनः कालः 737 तः 800 विक्रमाब्दे अभविष्यत्। नारी कवयित्री विज्जिका दण्डीनं स्मरति। अतः सा विज्जिका कथयति नीलोत्पलदलश्यामां विज्जिकां मामजानता वृथेव दण्डिना प्रोक्ता सर्पशुक्ला सरस्वती। विज्जिका यदि दण्डिनं स्मरति तर्हि विज्जिकायाः कालः 750 तः आरभ्यते। तर्हि तस्याः प्रागेव दण्डिनः स्थितिकालः भवेत् इत्युक्ते 700 तः 750 विक्रमाब्दान्तराले स्यात्। इयं या विज्जिका आसीत् सा च विज्जिका द्वितीयपुलकेशिनः पुत्रस्य चन्द्रादित्यस्य पट्टराज्ञी आसीत्। एतस्याः विज्जिकायाः अन्यनाम भट्टारिका अपि भवति। दण्डिनः वास्तविककालः 700 तः 750 विक्रमाब्दः एव भवति इति निर्णयः। इदानीं दशकुमारचरितविषये
आलोचयामः। दण्डिनः प्रसिद्धं गद्यकाव्यं दशकुमारचरितं भवति। दशकुमारचरितस्य त्रयः भागाः सन्ति। ते च भागाः इत्थं भवन्ति। नंबर 1 पूर्वपीठिका, नंबर 2 दशकुमारचरितं, नंबर 3 उत्तरपीठिका इति। दशकुमारचरितग्रन्थस्य वर्ण्यविषयः अयं भवति यथा दशानां कुमाराणाम् अति पौरुषवर्णनम्। दशकुमारचरिते मगधराजस्य राजहंसपुत्रस्य राजवाहनस्य तथा तन्मन्त्रीणां नवानां कुमाराणां देश विदेश भ्रमण अनुभवानां सुंदर वर्णना कृता अस्ति। दण्डी पदलालित्य कारणात् प्रसिद्धिम् अवाप्नोत्, अतः उच्यते दण्डिनः पदलालित्यम्। यदि दण्डी पदलालित्य कारणात् प्रसिद्धिम् अवाप्नोत् तर्हि तत्र अनेकानि कारणानि भवन्ति। तानि कारणानि इदानीम् उच्यन्ते। नंबर 1 पदानि प्रसाद मधुराणि भवन्ति। नंबर 2 ललित ललितानि भवन्ति। नंबर 3 भावगर्भितानि भवन्ति। नंबर 4 भव्य भाव समभिव्यक्तियुक्तानि सन्ति। नंबर 5 कोमल कल्पना कमनीयानि भवन्ति। नंबर 6 विचार वैषद्ययुक्तानि विद्यन्ते। नंबर 7 कृतिगतानि सन्ति। नंबर 8 अनुप्रासालंकारमयानि विद्यन्ते। नंबर 9 पात्र सजीवतापूर्णानि सन्ति। नंबर 10 हास्य विलासमयानि विद्यन्ते। नंबर 11 व्यंग्य भंगी समन्वितानि भवन्ति। नंबर 12 हृदयंगमानि सन्ति। नंबर 13 सर्वप्ररोचकानि विद्यन्ते। एतेभ्यः त्रयोदश कारणेभ्यः दण्डिनः पदलालित्यम् इति सर्वे वदन्ति। दशकुमारचरितस्य अंगीरसः अद्भुतरसः भवति। दशकुमारचरिते इतोपि प्रधानरसः अथवा अंगीरसः वीररसः भवति इति केषांचन ऐतिहासिकानाम् अयम् एव अभिप्रायः वर्तते। दशकुमारचरितस्य नैकाः टीकाः वर्तन्ते। नाम दशकुमारचरितम् आश्रित्य अनेके टीकाकाराः टीकाः व्यलिखन्। यथा नंबर 1 पददीपिका टीका प्राचीना पूर्वपीठिकायाः। नंबर 2 चंद्रकला टीका शेषराज शर्मा रेग्मी नवीना टीका। नंबर 3 पदचंद्रिका टीका
कवीन्द्राचार्य सरस्वती मध्यभागस्य। नंबर 4 भूषणा टीका शिवरामः मध्यभागस्य। नंबर 5 लघुदीपिका टीका भानुचन्द्रः मध्यमभागस्य। नंबर 6 बालबोधिनी टीका ताराचरण भट्टाचार्यः पूर्वपीठिकायाः मध्यभागस्य। नंबर 7 उत्तरपीठिकायाः कापि टीका नास्ति। दशकुमारचरिते पंच उच्छ्वासाः सन्ति पूर्वपीठिकायां। दशकुमारचरितस्य पूर्वपीठिकायाः प्रधाननायकः राजवाहनः भवति। दशकुमारचरितस्य पूर्वपीठिकायाः प्रधाना नायिका अवंतिसुंदरी अस्ति। दशकुमारचरिते यदि वीररसः मुख्यो भवेत् तर्हि तत्र ओजो गुणः भवेत्। दशकुमारचरिते कस्मात् कारणात् ओजो गुणः भवति इत्युक्ते दीर्घसमासकारणात्, अतः उच्यते ओजो समासभूयिष्ठम्। यदि दशकुमारचरिते ओजो गुणः वीररसः भवति तर्हि कैशिकी वृत्तिः भवति। यदि दशकुमारचरिते ओजो गुणः वीररसः कैशिकी वृत्तिः भवेत् तर्हि गौडीरिति भवेत्। दशकुमारचरिते औष्ठ्यवर्णानां प्रयोगं दण्डी नैव अकरोत्। दशकुमारचरिते यदि अद्भुतरसः अंगीरसः भवति तर्हि तत्र निर्वहणसन्धिः भवति, अतः उच्यते कार्ये निर्वहणेऽद्भुतम्। अवंतिसुंदरी कथा गद्यकाव्यं भवति। अवंतिसुंदरी कथा गद्यकाव्यस्य कथाकोटौ अंतर्भवति। अवंतिसुंदरी कथा हर्षचरित गद्यकाव्यस्य समाना भवति। अवंतिसुंदरी गद्यकाव्यस्य भूमिकायां दण्डी एतान् एव कविवरान् अस्मरत् ते भवन्ति यथा नंबर 1 वाल्मीकि, नंबर 2 व्यासः, नंबर 3 सुबन्धुः, नंबर 4 गुणाढ्यः, नंबर 5 शूद्रकाः, नंबर 6 भासाः, नंबर 7 प्रवरसेनाः, नंबर 8 कालिदासाः, नंबर 9 नारायणाः, नंबर 10 बाणभट्टाः, नंबर 11 मयूराः इत्येतान् कविवरान् सच दण्डी एव स्मरणम् अकरोत्। अवंतिसुंदरी कथायाः आरम्भः पद्येन एव कृतः अस्ति। बाणभट्टस्य उक्तविषयान् अवंतिसुंदरी कथायां पुनरुक्तम् अकरोत् महाकवि दण्डी। बाणभट्टस्य भाषा भाव
वर्ण्य विषयान दंडी अवंति सुंदरी कथायाम पुनरुक्तान एव अकरोत् ओजस्समासभूयिष्ठम् इति वाक्यं दंडी एव अवदत्। ओजस्समासभूयिष्ठम् इति वाक्यं दंडी अवंति सुंदरी कथा इत्यस्मिन्नव गद्यकाव्ये अवोचत्। दंडिनः कला परिच्छेदः इति यः ग्रन्थः अस्ति स च ग्रन्थः काव्यादर्श ग्रन्थस्य अग्रिमभागः अथवा पूर्वभागः भवति। छन्दोविच्छित्ति ग्रन्थः काव्यादर्श ग्रन्थस्य भागविशेषः भवति। दंडी कलाविच्छित्ति छन्दोविच्छित्ति ग्रन्थयोः विषये काव्यादर्शे एवं अकथयत् यथा इत्थं कलाचतुष्षष्ठी विरोधः साधुनीयतां तस्याः कलापरिच्छेदे रूपमाविर्भविष्यति। पद्यं चतुष्पदी तच्च वृत्तं जातिरिति द्विधा। छन्दोविच्छित्त्यां शकलास्तत्प्रपञ्चो निदर्शिताः। दंडिना यदेव द्विसन्धानकाव्यं रचितं तदेव द्विसन्धानकाव्यं शृंगारप्रकाशे ग्रन्थे स्मरति भोजराजः। अद्य एतावत्पर्यन्तं षष्ठभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः सप्तमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।